सर्वेभ्यः नमस्काराः। सुप्रभातं च। अद्यतनीय कक्षां प्रति सर्वेभ्यः सादरं स्वागतं। वयम् इदानीं कक्षाम् आरभामहे। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय साविद्याया विमुक्तये आयासाया परं कर्म विद्यान्याशिल्पनैपुणम्। ततः परं मातृश्रीः अनुवर्तिष्यसि। सर्वेभ्यः नमस्काराः। श्रीगुरुभ्यो नमः। ह्यः अस्माभिः यदधीतं तत्र प्रश्नाः सन्ति वा? हरि ओम्। नास्ति मातृश्री, यदि अन्येषां प्रश्नाः सन्ति चेत् प्रष्टुम् अर्हामः। तर्हि प्रश्नाः न सन्ति इति मत्वा अग्रे गच्छामि। ह्यः अस्माभिः चत्वारि शृङ्गा त्रयो अस्य पादा इति शब्दस्य इत्युक्तौ परा पश्यन्ति मध्यमा वैखरी इति वाक्चतुर्धा। तत्र परा पश्यन्ति मध्यमा इति वाक्चतुष्टयं यद्वर्तते तत्तु न प्रकाशितं भवति। वैखरी इति या अन्तिमा वाक् तुरीया वाक् सा एव लोके श्रूयते, श्रोतुं शक्नुमः। यः अवैयाकरणः सः तुरीयं वाचमेव जानाति, अन्तिमं वैखरीम्, अन्यां तु नैव जानाति। यः वैयाकरणः सः तु सर्वं अन्यदपि त्रयं परा पश्यन्ति मध्यमाम् अपि जानाति इत्यस्मात् सः ज्ञातुं शक्नोति। एवं परा या वाग् वर्तते सा एव स्फोटः, सः एव स्फोटः, नित्यः शब्दः इति सः एव उच्यते इत्यादि विचाराः अस्माभिः ह्यः अधीताः। अग्रिमं तावत् उतत्वः इति प्रयोजनेषु अग्रिमं प्रयोजनं तावत् उतत्वः इति। उतत्वः पश्यन् न ददर्श वाचम्, उतत्वः शृण्वन् न शृणोत्येनाम्, उतोत्वस्मै तन्वं विसस्रे जायेव पत्य उशती सुवासाः इति प्रयोजनम्। अत्र मन्त्रे आदिमपङ्क्तिद्वये तावत् निन्दा कृता वर्तते। अग्रे तावत् वैयाकरणस्य विषये उक्तं वर्तते। तत्र या वाग् वर्तते तां वाचं पश्यन्नपि न ददर्श कश्चन एकः तादृशीं वाचं पश्यन्नपि, विदुषां निन्दनम् अत्र कृतं वर्तते, पश्यन्नपि न ददर्श सः। इत्युक्तौ शब्दं शृणोति चेदपि अर्थस्य प्रकाशः तस्मै न जातश्चेत् तत् प्रयोजनं, सः अविद्वान् इत्येव अर्थः अवैयाकरणस्य विषये आदौ उक्तं वर्तते। शृण्वन्नपि शब्दं शृण्वन्नपि शब्देन यः अर्थः अभीप्सितः सः अर्थः न ज्ञायमानः इत्यस्मात् शृण्वन्नपि येनां वाचं न शृणोति इत्यर्थः। एवं कथं वाक् यः विद्वांसः तस्मै कथं तेन साकं वाक् कथं भवति इत्युक्तौ स्वयमेव वाक् तेन यः अर्थः उच्यमानः तम् अर्थं यः विद्वान् तस्मै वाक् स्वयं प्रकाशते इत्यर्थः। तेन विशेषतया प्रयत्नः विधेयः इति नास्ति,
स्वमात्मानं वाक् स्वस्य आत्मानं स्वयमेव प्रकाशते यः विदुषः विद्वान् तस्मै इत्यर्थः। यथा पतिः यः वर्तते तस्मै पत्नी यथा कामयमानाय पतये यथा पत्नी स्वमात्मानं प्रकाशयति तद्वत् वाक् यः विद्वान् तस्मै वाक् स्वमर्थं प्रकाशयति इत्यर्थः। यः विद्वान् सः तु वाचा यः अर्थः उच्यमानः तमर्थं पश्यन्नपि न पश्यति, शृण्वन्नपि न शृणोति, तथा भवति तस्मै। परन्तु यः विद्वान् तस्मै तु वागेव स्वयम् अर्थं प्रकाशयति इत्यर्थः। यः विद्वान् तस्मै, अतः यथा वाक् स्वमात्मानं प्रकाशयेत, वाक् नः अस्माकं स्वमात्मानं प्रकाशयेत इत्यध्येयं व्याकरणम् इत्युच्यते। अवगतम्? हरि ओम्। अवगत। तदेव उक्तम्, उतत्वः पश्यन्न ददर्श वाचम्, उतत्वः शृण्वन् न शृणोत् येनां वाचं कश्चन, उत इति अपि इत्यस्मिन् अर्थे, तु इति कश्चन एकः, कस्मैश्चित् एकस्मै वाक् स्वयं वाक् वाचं सः शृण्वन्नपि न शृणोति, वाचं पश्यन्नपि न पश्यति इति। उतः तु अस्मै तन्वं विसस्रे जायेव पत्ये उशती सुवासाः इति। अपि खल् वेकः, अपि उत इति अपि शब्दार्थ, अपि इत्यस्मिन् अर्थे प्रयुक्तः। अपि खल् वेकः पश्यन् न पश्यति, अपि खल् वेकः शृण्वन् न शृणोति, एनाम् इति अविद्वांसमाहार्धम् इति। अविद्वांसाय सः विषयः उक्तः। उत तु अस्मै तन्वं विसस्रे इत्युक्तौ तनुं विवृणुते इत्यर्थः। तनुविस्तारे इति धातोः रूपमिदं तनुं विसस्रे इति, तन्वं विसस्रे इति, तनुं विवृणोति, जायेव पत्ये उशती सुवासाः इति। तद्यथा जायेव पत्ये कामयमाना सुवासाः स्वात्मानं विवृणुते, एवं वाग्विदे स्वात्मानं विवृणुते। वाङ् नः आत्मानम् इत्यध्येयं व्याकरणम् इति उतत्वः इत्यत्र उक्तम् इत्यर्थः। पङ्क्त्यर्थः अवगतः वा? आं भगिनि। आम्। अत्र तु शब्दः यः प्रयुक्तः सः अन्यवाचि कश्चिदेकः इत्यस्मिन् अर्थे प्रयुक्तः। तु शब्दः अन्यवाचि इत्युक्तौ कश्चित् इत्यस्मिन् अर्थे प्रयुक्तः। उत शब्दः तावत् अपि इत्यस्मिन् अर्थे प्रयुक्तः। अपि इत्यस्मिन् अर्थे लोके उत शब्दस्य प्रयोगः नास्ति, परन्तु अत्र भिन्नक्रमः इत्युक्तौ भाष्यकारैः कश्चन अन्यक्रमः आचरितः अत्र, अतः उत इति शब्दः अपि इत्यस्मिन् अर्थे प्रयुक्तः। तदेव वक्ति तत्र प्रदीपकारः। तु शब्दः अन्यवाची, उत शब्दः अपि शब्दार्थे, स च भिन्नक्रमः। प्रत्यक्षेण शब्दस्वरूपमुपलभमानः अपि अर्थ अपरिज्ञानात् न पश्यति इत्यर्थः। इत्युक्तौ प्रत्यक्षेण शब्दं सः पश्यति, अपि च शृणोति चेदपि शब्देन यः अर्थः उच्यमानः तमर्थं ज्ञातुं न शक्नोति सः इत्यर्थः। तदेव उक्तं, प्रत्यक्षेण शब्दस्वरूपम् उपलभमानः अपि अर्थ अपरिज्ञानात् न पश्यति इत्यर्थः। उतो इत्यत्र पूर्वं मूले तावत्
मन्त्रः उतत्वः पश्यन् न ददर्श इत्यत्र उतो इति वर्तते। तत्र उत उ इति उभयोः निपातयोः समाहारः कृतः इत्यर्थः। अविद्वांसमाहार्धमिति अविद्वांसलक्षणम् अर्थम् अर्धर्चम् आह इत्यर्थः। अवगतम्? अर्धर्च इत्युक्ते अर्धर्च इत्युक्तौ अर्धं ऋचम् ऋक् वेदः इत्यर्थः। अग्रे सक्तुमिव इति प्रयोजनप्रयोजनेषु अग्रिममुच्यते सक्तुमिव इति। सक्तुमिव तित उना पुनन्तः यत्र धीराः मनसा वाचमक्रमता अत्रा सखायः सख्यानि जानते भद्रैषा लक्ष्मीर्निहिताधिवाची इति प्रयोजनप्रयोजनेषु अग्रिमम्। तत्र सक्तुः इत्युक्तौ धान्यविशेषः इत्यर्थः। तादृशं धान्यविशेषं यथा ततवद्वा तुल्यवद्वा इत्युच्यते। धान्यविशेषस्य शोधं वयं कुर्मः लोके रन्ध्रयुक्तपात्रविशेषेण तस्य शोधनं कुर्मः। अथवा ततवत् इत्युक्तौ अस्माभिः कन्नडभाषायां मोरा इत्युच्यते। हिन्दीभाषायां वा अथवा आङ्ग्लभाषायां वा किम् उच्यते तस्य इति मया न ज्ञायते। किमुच्यते इति कैश्चित् वक्तुं शक्यते? इत्युक्तौ धान्यस्य शोधं कुर्मः खलु। हरि ओम्। सीव् इति वक्तुं शक्यते। एवं वा? इत्युक्तौ तत् रन्ध्रयुक्तपात्रं। रन्ध्रयुक्तपात्रम् एकम्, इतोपि एकम् उपयुज्यते खलु। मोरा इति उच्यते। हिन्दीभाषायाम् अथवा आङ्ग्लभाषायां किमुच्यते तस्य इति मया न ज्ञायते। तादृशपात्रविशेषेण यथा धान्यानां शोधनं क्रियते तद्वत् यः वैयाकरणः सः एव असाधुशब्देभ्यः साधुशब्दान् विविच्य ज्ञातुं शक्नोति। तस्मात् विविच्य ज्ञानं प्राप्नुमः इत्यध्येयं व्याकरणम् इत्युच्यते। एवं विविच्य ज्ञानं यदा प्राप्नुमः तदैव अस्माभिः यद् अभीप्सितं तत् प्राप्तुं शक्यते इति। यथा तत्र शब्दज्ञानात् मोक्षप्राप्तिर्भवति इत्युच्यते। कथं शब्दज्ञानात् मोक्षप्राप्तिः इत्युक्तौ साधु शब्दज्ञानेन मोक्षः प्राप्यते। तत्र सखायः सखानि जानते इत्युक्तौ सखायः इत्यस्य येषां समाना बुद्धिः वर्तते इति ते सखायः भवन्ति। इत्युक्तौ समीचीना बुद्धिः। साधु असाधु शब्दज्ञानं येभ्यः वर्तते ते सखायः। तेषां सायुज्यम् इत्युक्तौ ब्रह्मप्राप्तियोग्यत्वं तेभ्यः वर्तते इत्यर्थः। मोक्षप्राप्तिमार्गः यः वर्तते सः मार्गः तावत् दुष्करः मार्गः वर्तते। तादृशं मार्गं एकेनैव उपायेन ज्ञातुं शक्यते। सः च उपायः केन इत्युक्तौ शब्दज्ञानेन। तादृशं शब्दज्ञानं यः वैयाकरणः सः एव प्राप्तुं शक्नोति, नान्ये।
कुतः सः एव प्राप्तुं शक्नोति इत्युक्तौ वैयाकरणस्य वाचि लक्ष्मीः निहिता वर्तते। भद्रैषा लक्ष्मीः वैयाकरणः यः तस्य वाचि निहिता वर्तते। अत्र लक्ष्मीः इत्युक्तौ लक्षणात् भासनात् प्रकाशनात् लक्ष्मीः इति इत्युक्तौ साधुशब्दानां भासनात् प्रकाशनात् तादृश योग्यत्वं तादृशं सामर्थ्यं यः वैयाकरणः तस्मै एव वर्तते। तादृश लक्ष्मीः तस्मिन्नेव भवति इत्यस्मात् यः वैयाकरणः सः एव सायुज्यं प्राप्तुं शक्नोति। सायुज्यम् इत्युक्तौ ब्रह्म प्राप्तुं शक्नोति। एवं न श्रूयते। मातृश्री न श्रूयमाणमस्ति। मातृश्री हरि ओम्। न, इदानीं श्रूयते, इदानीं श्रूयते। एतावता उक्तं श्रुतं वा? नास्ति हरि ओम्। नास्ति नैव। नास्ति, नैव श्रुतं। कियत्पर्यन्तं श्रुतं? श्रीः इत्युक्ते युज्यमान् सायुज्यं पर्यन्तं। एवं ये वैयाकरणाः ते एव सायुज्यं प्राप्तुं शक्नुवन्ति इति पर्यन्तम् अवगतं वा? आम् आम्, अस्तु अस्तु तदेव। सक्तुमिव तित उना पुनन्तः यत्र धीराः मनसा वाचम् अक्रमत अत्र सखायः सखानि जानते भद्रैषा लक्ष्मीर्निहिताधिवाची इति। तत्र सक्तुः इत्यस्य कः अर्थः इत्युक्तौ धान्यविशेषः इत्यर्थः। सचतेः दुर्धरो वा भवति। तत्र शच इति धातुः, सक्तुः इत्यत्र शच धातोः तुन् इति प्रत्ययः। सच इति धातोः तुन् प्रत्यये सक्तुः इति रूपं सिद्धम्। अथवा कस इति धातोः वैपरीत्यं यदा क्रियते, सक इति यदा क्रियते, एवं कसधातोः विपरीततया यदा पाठः क्रियते, तादृश कसधातोः तुन् प्रत्यये एव सक्तुः इति रूपं सिद्धम् इत्यर्थः। अवगतं वा? आम्। तदेव उक्तं। शचतेः दुर्धरो वा भवति। शचतेः दुर्धरो वा भवति, कसतेर्वा विपरीताद् विकसितः। दुर्धावो क्षम्यतां, दुर्धावो भवति, कसतेर्वा विपरीताद् विकसितो भवति। तित उ परिपवनं भवति, ततवद्वा तुन्नवद्वा इत्युक्तौ तित उ इत्युक्तौ पवनेन तस्य शोधः क्रियते। कथम् इत्युक्तौ ततवद्वा तुन्नवद्वा। धीराः इत्युक्तौ ध्यानवन्तः मनसा प्रज्ञानेन वाचम् अक्रमत वाचम् अकृषत इत्यर्थः। अत्र सखायः सख्यानि जानते। अत्र सखायः सन्तः
सखानि जानते सायुज्यानि जानते इत्यर्थः समानमनस्क इत्युक्तौ साधु असाधु शब्दज्ञानानन्तरं सायुज्यं जानते प्राप्नोति इत्यर्थः क्व इत्युक्तौ य एष दुर्गः मार्गः एकगम्यः वाग्विषयः सायुज्यं प्राप्तुं यः मार्गः वर्तते सः मार्गः दुष्करः मार्गः वर्तते सः मार्गः कथम् एकेनैव प्राप्तुं शक्यते वाचं ज्ञात्वा इति के पुनः जानन्ति इत्युक्तौ ये वैयाकरणः ते एव कुत एतत् कुतः ते एव ज्ञातुं शक्नुवन्ति इत्युक्तौ भद्रैषा लक्ष्मीः निहिताधिवाची तेषां वाचि लक्ष्मीः निहिता वर्तते तस्मात् येषां वाचि भद्रा लक्ष्मीः निहिता भवति येषां वैयाकरणानां वाचि भद्रा लक्ष्मीः निहिता भवति लक्ष्मीः इत्युक्तौ का इत्युक्तौ लक्षणाद् भासनाद्वा परिवृढा भवति सक्तुमिव इति एवं शचतेः शचसेवने इत्यस्य दुर्धाव इति दुःशोधः इत्यर्थः इत्युक्तौ दुर्धावः इत्यस्य कः अर्थः इत्युक्तौ दुःशोध्यं धान्यं भवति तादृशमपि धान्यं ततवत् तुन्नवत् यथा तुन्नवद्वा यत् पात्रं तादृशपात्रेण यथा शोधः क्रियते वायुसहायेन तद्वत् इत्यर्थः यथा तित उना सक्तोः तुषाद्य हरि ओम् हरि ओम् श्रूयते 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 यथा तितौना सक्तोः तुषादि अपनीयते तथा व्याकरणेन वाचः अपशब्दाः अपनीयन्ते अपशब्दाः इत्यर्थः इत्युक्तौ अपशब्दाः तद्वत् अपनीयन्ते इत्यर्थः कसतेरिति तत्र कसधातोः तुन् प्रत्ययः इत्युक्तं कथं तस्य वैपरीत्यं विपरीतात् तुन् प्रत्ययः इत्युक्तं वैपरीत्यं कथम् इत्युक्तौ पुरुषोदरादित्वाद् वर्णव्यत्ययः कर्तव्यः पुरुषोदरादिः इति एकः गणः वर्तते गणपाठः तत्र ये शब्दाः पठिताः तेषां शब्दानां वैपरीत्यं कर्तुं शक्नुमः इत्युक्तौ कस इत्युक्तौ सक इत्यपि भवितुम् अर्हति तद्वत् पुरुषोदरादित्वा तत्र वर्णव्यत्ययः ततवदिति विस्तारयुक्तमित्यर्थः तुन्नवदिति बृहच्छिद्रम् इत्युक्तौ किञ्चित् बृहत् छिद्रयुक्तं पात्रम् इत्यर्थः धीराः इति वैयाकरणाः वाचमक्रमत इति अपशब्देभ्यः विविक्तां कृतवन्तः मन्त्रे घस इति लुकि सति अक्रमत इति रूपं कथं सिद्धम् इत्युच्यते तत्र मन्त्रे घसः क्वर नशः दृचिकृ गमिजनिभ्यो लेः इत्यनेन लेः लुक् विधीयते लुकि सति अक्रत इति रूपं सिद्धम् इत्यर्थः अत्र सखायः इति अत्रा सखाय इति सखाय इत्यत्र दीर्घः कथम् इत्युक्तौ ऋचितुनुघ इति सूत्रं वर्तते तेन सूत्रेण तेन दीर्घः इत्यर्थः सखायः समानः समानख्यातयः भेदग्रहस्य निवृत्तत्वात् सर्वम् एकमिति मन्यन्ते ये ते सखायः इत्यर्थः सखानि इति सायुज्यानि इत्यर्थः सायुज्यम् इत्युक्तौ ब्रह्म प्राप्नुवन्ति इत्यर्थः एकगम्यः इति ज्ञानेनैव सायुज्यं कीदृशम् एकगम्यं ज्ञानेनैव प्राप्यः इत्यर्थः वाचि इति वेदाख्ये ब्रह्मणि या लक्ष्मीः वेदान्तेषु परमार्थसंविल्लक्षणोक्ता सैषा निहिता इत्यर्थः वेदान्तेषु यद् ब्रह्म उच्यते तदत्र विवक्षितं तादृशं ब्रह्म कथं प्राप्तुं शक्यते इत्युक्तौ वाचा एव ज्ञातुं शक्यते वाग् यदि
वाचं यदि सम्यक् जानाति वैयाकरणः तर्हि तावदेव ब्रह्मप्राप्तिः भवितुमर्हति। तस्मात् असाधुशब्देभ्यः साधुशब्दज्ञानं भवेदित्यध्येयं व्याकरणम् इति अत्र उक्तम्। अवगतं वा? आम् हरि आम् प्रश्नाः सन्ति वा? हरि ओम्। अग्रिमं सारस्वतीं याज्ञिकाः पठन्ति आहिताग्निरपशब्दं प्रयुज्य प्रायश्चित्तीयं सारस्वतीमिष्टिं निर्वपेत् इति। तत्र यज्ञकाले यदि यागे ये मन्त्राः पठ्यन्ते तेषु मन्त्रेषु यदि दुष्टः कदाचित् अज्ञानेन अपशब्दप्रयोगः कृतः स्यात् तर्हि अपशब्दप्रयोगः जातः इत्यस्मात् अपशब्दप्रयोगेण यदभीप्सितं तन्न प्राप्येत अपि च किञ्चित् दुष्टं किञ्चित् स्यात् तन्माभूदिति कृत्वा पुनः अपशब्दप्रयोगः कृतः इत्यस्मात् पुनः सारस्वती इति यागः कर्तव्यः भवति। सारस्वतीं पुनः कर्तव्यं। सारस्वती इति कश्चन यागः, सरस्वती सम्बद्धः यागः। तादृशं यागम् अपशब्दप्रयोगः मया कृतः इत्यस्मात् करोति याज्ञिकः। तादृशं तच्च प्रायश्चित्तं। यागे यः दोषः क्रियते तस्य दोषस्य वारणाय सरस्वती यागकरणं सरस्वती सम्बद्ध यागकरणं प्रायश्चित्तं। तद्वत् प्रायश्चित्तीयम् अस्माकं मा भूत् इत्यध्येयं व्याकरणम् इति। यदा अपशब्दप्रयोगः न क्रियते तदैव अपशब्दप्रयोगः कर्तुं न शक्यते यदि साधुशब्दाः ज्ञायन्ते तर्हि। तस्मात् प्रायश्चित्तीयाः वयं मा भूम इत्यध्येयं व्याकरणम् इत्युच्यते। अवगतम्? अवगतम्। तदेव उक्तं। याज्ञिकाः पठन्ति आहिताग्निरपशब्दं प्रयुज्य प्रायश्चित्तीयां सरस्वतीमिष्टिं निर्वपेत् इति याज्ञिकाः पठन्ति। तत्र प्रायश्चित्तीयाः मा भूम इत्यध्येयं व्याकरणम् इत्युच्यते। तत्र प्रायश्चित्तीयाः इति शब्दः कथम् उत्पन्नः इति प्रदीपकारैरुच्यते। वृद्धाच्छः इत्यनेन प्रायश्चित्तशब्दात् वृद्धाच्छः इत्यनेन छ प्रत्ययः विधीयते। ततः आयनेयीनीयः इत्यनेन सूत्रेण छ इत्यस्य स्थाने ईय इत्यादेशः। तदा च प्रायश्चित्तीयाः इति रूपं सिद्धम्। कस्मिन् अर्थे छ प्रत्ययः इत्युक्तौ भवार्थे छ प्रत्ययः विहितः। तदेव उक्तं भवार्थे वृद्धाच्छः प्रायश्चित्तीयाः इति। प्रायश्चित्ताय इत्युक्तौ पापशोधनाय श्रुतिस्मृतिविहिताय कर्मणि हिताः तन्निमित्तोत्पादकाः मा भूम इत्यध्येयं व्याकरणम्। प्रायश्चित्तीयाः वयं मा भूम इत्युक्तौ अपशब्दप्रयोगं न कुर्मः इत्यर्थः। अपशब्दप्रयोगः न कर्तव्यः इत्युक्तौ साधुशब्दज्ञानं प्राप्तव्यं। साधुशब्दज्ञानं च व्याकरणादेव शब्दज्ञानेनैव भविष्यति। तस्मात् प्रायश्चित्तीयाः मा भूम इत्यस्मात् व्याकरणाध्ययनं कर्तव्यम् इत्युक्तम्। अवगतम्? अवगतम्। अस्तु। अग्रे दशम्यां पुत्रस्य इति प्रयोजनम् उच्यते। ततः श्वः पश्यामः। सर्वैः अवगतम् इति भावयामः। ये केऽपि प्रश्नाः सन्ति चेत् अग्रिमावसरे प्रष्टुं शक्नुमः। सद्यः अत्र वयं मङ्गलश्लोकपुरस्सरं कक्षाम् इमां समापयामः।
योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि तत्कर्म यन्न बन्धाय सा विद्याया विमुक्तये आयासाया परं कर्म विद्यान्या शिल्पनैपुणम्। सर्वेभ्यः धन्यवादाः। राम राम च। अनेके धन्यवादाः। धन्यवादाः। धन्यवादः।